అందరికీ నమస్కారం. నా పేరు చంద్రశేఖర్. నేను రవీంద్ర భారతి స్కూల్లో 7వ తరగతి చదువుతున్నాను. ఈరోజు నేను లక్ష్మీ అష్టోత్తరం చెప్తాను. ఓం వందే పద్మాకరం ప్రసన్న వదనం సౌభాగ్యదాం భాగ్యదాం హస్తాభ్యాం మభయప్రదాం మణికణైర్ నానావిధై భూషితాం భక్తాభీష్టఫలప్రదాం भक्ताभीष्टफलप्रदां हरिहर ब्रह्मादिभिस्सेविताम् पार्श्वे पङ्कजशङ्खपद्मनिधिभिः दृप्त्यां सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतराङ्कुशगन्धमाल्यशोभे भगवति हरिवल्लभे मनोग्ने त्रिभुवनभूतिकरि प्रसीद मह्यम्. प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मामलयां पद्मां शुचिं स्वाहां स्वरां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीं अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां शीरोधसंभवां अनुग्रहपरां वृद्धिम् अनघां हरिवल्लभां अशोकामवृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां सदाभिमुखीं रमां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपाम् इन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवगिरीं सतीं विमलां विश्वजननीं पुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करिणीं बिल्वनिलयां वरारोहांशिशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रेण सौम्यां शुभप्रदां नृपवेश्वरगतानन्दां वरलक्ष्मीं वसुप्रदां शुभामिरण्यप्राकारां समुद्रतरयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्ररजतनयां श्रीरङ्गदामेश्वरीं दासीभूतसमस्तदेववन्तां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यं कुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोध्वजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद नमृतां शरण्ये. धन्यवादः.